नमस्कार। संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठों में आपने कर्तरी प्रयोगों और कर्मणी प्रयोगों के विषय में जानकारी प्राप्त की। आइए अब हम भाववाचक प्रयोगों के विषय में अभ्यास करते हैं। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं ज्ञातवन्तः यत् सकर्मक धातूनां प्रयोगः द्विधा, कर्तरि प्रयोगः, कर्मणि प्रयोगश्च इति। एवमेव अकर्मक धातूनां प्रयोगः द्विधा, कर्तरि प्रयोगः, भावे प्रयोगश्च इति। कर्तरि प्रयोगे, कर्मणि प्रयोगे च वयं बहुविधान् अभ्यासान् कृतवन्तः। अस्मिन् अवसरे भावे प्रयोगस्य विषये जानीमः। कानिचन अकर्मक धातूनां रूपाणि स्मरामः। भवति, हसति, तिष्ठति। एतेषां भावे प्रयोगे रूपाणि एवं भवन्ति। भवति, भूयते, हसति, हस्यते, तिष्ठति, स्थीयते। इदानीम् अहं कानिचन क्रियापदरूपाणि वदामि, भवन्तः भावे प्रयोगे तानि परिवर्त्य वदन्तु। यथा तिष्ठति, स्थीयते, हसति, हस्यते, पतति, पत्यते, विकसति, विकस्यते, गर्जति, गर्ज्यते, धावति, धाव्यते, उत्तिष्ठति, उत्थीयते। वयमिदानीं कानिचन वाक्यानि वदामः यत्र कर्तृपदम् एकवचनान्तमेव भवेत्। यथा सः शक्नोति, तेन शक्यते, हरिणः धावति, हरिणेन धाव्यते। एवं प्रकारेण भवन्तः वाक्यद्वयं वदन्तु। एकं कर्तरि प्रयोगे, अन्यच्च भावे प्रयोगे। भवान् वदतु। सिंहः गर्जति, सिंहेन गर्ज्यते। युवकः उत्तिष्ठति, युवकेन उत्थीयते। नदी प्रवहति, नद्याः प्रोह्यते। नद्या प्रौह्यते। नदी प्रवहति, नद्याः प्रोह्यते। समीचीनम्। शिशुः रोदिति, शिशुना रुद्यते। पुष्पं विकसति, पुष्पेण विकस्यते। अश्वः धावति, अश्वेन धाव्यते। नर्तकी नृत्यति, नर्तक्या नृत्यते। पर्णं पतति, पर्णाः पत्यते। पर्णं पतति, पर्णेन पत्यते। वदतु। पर्णं पतति, पर्णेन पत्यते। मन्त्रिः उपविशति, मन्त्रिणा उपविश्यते। मन्त्री। पुनः वदतु। मन्त्री उपविशति, मन्त्रिणा उपविश्यते। जलं स्रवति, जलेन श्रूयते। शुनकः भषति, शुनकेन भष्यते। जलं तिष्ठति, जलेन स्थीयते। उत्तमम्। भवन्तः सम्यक् रूपेण एतानि रूपाणि जानन्ति, वाक्यप्रयोगमपि जानन्ति। भवति, भूयते, हसति, हस्यते, तिष्ठति, स्थीयते इत्यादि कर्तरी एवं भाववाचक लट लकार के रूप हैं। अभी आपने देखा ही है कि
भाववाचक रूपों का प्रयोग कैसे होता है? भावे प्रयोगे किंचित वैशिष्ट्यम् अस्ति। भावे प्रयोगे भावः प्रधानः, तन्नाम धात्वर्थः प्रधानः। अत्र कर्म न भवति, अकर्मकधातूनामेव भावे प्रयोगः इति वयं जानीमः। अत्र कर्तृपदस्य वचनम् एकवचनं द्विवचनं बहुवचनं वा भवतु, क्रियापदं तु एकवचनान्तमेव तिष्ठति। एकम् उदाहरणं पश्यामः। यथा सिंहः गर्जति। अस्य भावे प्रयोगः एवं भवति। सिंहेन गर्ज्यते। इदानीं सिंहौ इदानीम् अहं सिंहौ गर्जतः इति वाक्यस्य परिवर्तनं करोमि। भावे प्रयोगे तु सिंहाभ्यां गर्ज्यते इत्येव। कर्तृपदं द्विवचनान्तं भवति चेदपि क्रियापदस्य तु एकवचनमेव भवति। सिंहाभ्यां गर्ज्यते। सिंहाः गर्जन्ति इति कर्तरिप्रयोगे, भावे प्रयोगे तु सिंहैः गर्ज्यते इत्येव। तन्नाम भावे प्रयोगे कर्तृपदस्य वचनं भिन्नं भिन्नं भवति चेदपि क्रियापदं तु एकवचनान्तमेव भवति। इदानीम् अहं कानिचन उदाहरणानि भावे प्रयोगे वदामि यत्र कर्तृपदम् एकवचनान्तम् अस्ति। भवन्तः तस्य द्विवचनान्तरूपेण बहुवचनान्तरूपेण परिवर्त्य वदन्तु। बालेन हस्यते। बालाभ्यां हस्यते। बालैः हस्यते। शिशुना रुद्यते। शिशुभ्यां रुद्यते। शिशुभिः रुद्यते। युवकेन उपविश्यते। युवकाभ्याम् उपविश्यते। युवकैः उपविश्यते। तेन स्थीयते। ताभ्यां स्थीयते। तैः स्थीयते। तैः स्थीयते। तैः स्थीयते। उत्सवेन भूयते। उत्सवाभ्यां भूयते। उत्सवैः भूयते। वृद्धेन उत्थीयते। वृद्धाभ्याम् उत्थीयते। वृद्धैः उत्थीयते। भाव प्रयोग में भाव अर्थात धात्वर्थ ही प्रधान होता है और क्रियापद सर्वदा एक वचनांत होता है। आपने जो उदाहरण देखे उनमें सर्वत्र ऐसी ही व्यवस्था थी। अहमिदानीं कर्तरि प्रयोगे कानिचन वाक्यानि वदामि। भवन्तः भावे प्रयोगे तत् परिवर्त्य वदन्तु। यथा कार्यक्रमः भवति। कार्यक्रमेण भूयते। दुःखिनः रुदन्ति। दुःखिभिः रुद्यते। सिंहाः गर्जन्ति। सिंहैः गर्जते। बालकाः तिष्ठन्ति। बालकैः स्थीयते। हरिणौ धावतः। हरिणाभ्यां धाव्यते। पुनः वदन्तु। हरिणाभ्यां धाव्यते। पुष्पाणि विकसन्ति।
पुष्पैः विकस्यते शुनकौ भषतः शुनकाभ्यां भष्यते श्रीधरः उपविशति श्रीधरेण उपविश्यते सः धावति तेन धाव्यते पर्णानि पतन्ति पर्णैः पत्यते वृद्धः उत्तिष्ठति वृद्धेन उत्थीयते समीचीनं भवन्तः सर्वेपि भावे प्रयोगे वाक्यकथने अतीव निपुणाः सञ्जाताः। कर्तरी प्रयोग से भाव प्रयोग में कैसे परिवर्तन करना है ये आपने अभी देखा। भावे प्रयोगे अन्यमपि एकम् अंशं स्मरामः यत् क्रियापदं सर्वदा अपि एकवचनान्तमेव भवति इति जानीमः। तथैव क्रियापदं प्रथमपुरुष एकवचनान्तमेव भवति इत्यपि स्मरणीयम्। एवञ्च भवन्तः सर्वेपि कर्तरि प्रयोगे, कर्मणि प्रयोगे, भावे प्रयोगे च सम्यक् वाक्यानि रचयितुं प्रयोक्तुं च समर्थाः सञ्जाताः। वयमिदानीम् एकं सुभाषितं शृणुमः। संपत्सु महतां चित्तं भवत्युत्पलकोमलम् संपत्सु महतां चित्तं भवत्युत्पलकोमलम् आपत्सु च महाशैल शिलासङ्घातकर्कशम् आपत्सु च महाशैल शिलासङ्घातकर्कशम् संपत्सु महतां चित्तं भवत्युत्पलकोमलम् संपत्सु महतां चित्तं भवत्युत्पलकोमलम् आपत्सु च महाशैल शिलासङ्घातकर्कशम् आपत्सु च महाशैल शिलासङ्घातकर्कशम्। अस्मिन् सुभाषिते महात्मनां स्वभावः वर्णितः अस्ति। यदा सम्पद् भवति तदा महात्मनां चित्तं तु उत्पलमिव कोमलं भवति। यदा आपद् भवति तदा महाशैल शिलासङ्घातः इव कर्कशं भवति महात्मनां चित्तम्। एवं तत्तत् कालोचितरीत्या महात्मनां चित्तं परिवर्तते। सुभाषित का अर्थ। संतों का हृदय समृद्धि काल में तो कमल के समान कोमल होता है तथा विपत्ति काल में महाशैल समूह के समान कठोर होता है। अहमिदानीम् एकां कथां वदामि। रामदासः नाम गुरुः आसीत्। सः सदा प्रभुध्याने निरतः भवति स्म। तस्य अनेके शिष्याः गुरुभक्तिपरायणाः आसन्। गुरोः आज्ञायाः परिपालनं श्रद्धया कुर्वन्ति स्म ते। एकदा गुरुः निश्चयं कृतवान् यत् अहं शिष्याणां परीक्षां करोमि इति। अतः सः उद्यानात्
एकं फलम् आनीतवान्। पश्चात् तत् रहसि तस्य चरणे बद्धवान्। केनापि यथा न ज्ञायेत तथा तस्य उपरि चातुर्येण वस्त्रपट्टिकाम् अपि बद्धवान्। अनन्तरदिने पादवन्दनार्थम् आगताः शिष्याः पीडया आक्रन्दनं कुर्वन्तं गुरुं दृष्टवन्तः। कश्चन शिष्यः गुरुं पृष्टवान्, गुरुवर्य, किं जातं? किमर्थम् एवम् आक्रन्दनं करोति भवान् इति। तदा गुरुः उक्तवान्, मम पादे एकः पिटकः जातः। ह्यः आरभ्य महतीं वेदनाम् अनुभवन् अस्मि तेन कारणेन इति। सहसा एव अपरः शिष्यः गुरुम् उक्तवान्, गुरुवर्य, शीघ्रमेव वैद्यालयं गत्वा औषधम् आनेष्यामि इति। तदा गुरुः उक्तवान्, शिष्याः, न औषधेन किमपि प्रयोजनम्। एतस्य उपशमनार्थम् अस्ति एकः उपायः। यदि कोऽपि एतस्मात् पिटकात् स्वमुखेन पूयं चूषेत् तर्हि एषा वेदना अपगच्छेत् इति। गुरोः वचनं श्रुत्वा सर्वेपि शिष्याः स्तब्धाः जाताः। परस्परं मुखम् अवलोकयन्तः तूष्णीं स्थितवन्तः। क्षणाभ्यन्तरे एव तेषां मुखानि म्लानानि जातानि। गुरौ पूज्यभावः आदरः च सर्वेषाम् अस्ति एव। अतः गुरोः निमित्तं यत्किमपि कर्तुं ते सिद्धाः एव। परन्तु एषः क्षणः विलक्षणः। पिटकस्थं पूयं तु विषमेव ननु? यदि तत् मुखेन चूषेत् तर्हि चूषणकर्तुः शरीरे अपि तादृशाः पिटकाः भवेयुः खलु? कदाचित् मरणम् एव सम्भवेत्। अतः सर्वेपि शिष्याः म्लानवदनाः जाताः, किमपि न उक्तवन्तः एव। तदा रामदासः उक्तवान्, गुरोः प्राणरक्षणार्थं साहसकार्यं कर्तुं भवत्सु कोऽपि शिष्यः समर्थः नास्ति वा इति। तदा कश्चन शिष्यः अग्रे गत्वा पिटकात् स्वमुखेन पूयं चूषितुम् आरब्धवान्। अहो आश्चर्यं, पिटकात् पूयं तु न निर्गतमेव, किन्तु अमृतमधुरः आम्ररसः निर्गतः। गुरुः शिष्यस्य साहसकार्यं दृष्ट्वा अतीव आनन्दितः जातः। सः तम् उक्तवान्, तस्य प्रशंसामपि कृतवान्। तस्य प्रशंसां कुर्वन् गुरुः उक्तवान्, वत्साः, यः विषं पातुं सज्जः भवति सः एव अमृतं प्राप्नोति। यतः तादृशं कार्यं कर्तुम् अतीव धैर्यम् आवश्यकम्। यदि धैर्यमस्ति तर्हि सर्वमपि साधयितुं शक्नोति। एषा लोकनीतिः। अतः एषः शिष्यः अग्रे नृपः भविष्यति। एतस्य साहसकार्यं दृष्ट्वा अहम् अतीव सन्तुष्टः अस्मि इति। एषः एव बालकः भाविनिकाले छत्रपतिः शिवाजिः इति ख्यातिं गतः। कथायाः अर्थः ज्ञातः खलु? आम्, ज्ञातः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ ये पाठ यहीं समाप्त होता है। अगले पाठ में हम फिर मिलेंगे इसी वादे के साथ। धन्यवाद।